अथ श्रीसूतसंहितायाम् शिवमाहात्म्यखण्डे नवमोऽध्यायः नैमिषीया ऊचुः तोयात् कथम् भूमिः समुद्धृता तदस्माकं समासेन बद सर्वार्थवित्तमा सूतौ वाच आसीदे कार्णवम् घोरमभिभागम् तमोमयम् शान्तानलादिकम् सर्वम् न प्राज्ञायत किञ्चन तदैवैकाम्बुधौ नष्टे जगति स्थावरादिके विष्णुः साक्षात् समुद्भूतस्तदा तस्मिन्महोदधौ स पुनर्वेदविश्रेष्ठाः सहस्राक्षः सहस्रपात् सहस्रशीर्षा पुरुषो द्विजा नारायणाभिधः सुस्वापसलिले शिवम् परमकारणम् ऋतम् सत्यम् परम् ब्रह्म पुरुषम् साम्बमीश्वरम् ऊर्ध्वरेतम् विरूपाक्षम् हृदि ध्यायन्महेश्वरम् इमम् चोदाहरन्यत्र श्लोकम् नारायणम् प्रति आपो नारा इति प्रोक्ता आपो वै नरसूनवः तायदस्यायनम् तेन प्रोक्तो नारायणः स्वयम् स पुनर्देवदेवस्य शिवस्य परमात्मनः आज्ञया सलिले मग्नाम् महीमुद्धर्तुमिच्छया वाराहं रूपमास्थाय महापर्वतसन्निभम् अट्टहासम् द्विजाः कृत्वा प्रविश्य चारसातलम् दंष्ट्राभ्याम्बुज्जहारयिणाम् महीमन्तर्गताम् जले तस्य दंष्ट्राग्रविन्यस्तामणुप्रायाम् महीमिमाम् दृष्ट्वा विस्मयमापन्ना जनलोकनिवासिनः ते पुनर्वेदविश्रेष्ठाः सिद्धा ब्रह्मर्षयो हरिम् अस्तु वन्श्रद्धया विष्णुम् महाबलपराक्रमम् ब्रह्मर्षय ऊचुः नमस्ते देवदेवानामादिभूत सनातना पुरुषाय पुराणाय नमस्ते परमात्मने जरामरणरोगादिविहीनायामलात्मने ब्रह्मणां पतये तुभ्यं जगतां पतये नमः लोकालोकस्वरूपाय लोकानां पतये नमः शङ्खचक्रगदापद्मपाणये विष्णवे नमः नमो हिरण्यगर्भाय श्रीपते भूपते नमः नमः स्वयं भुवे तुभ्यम् सूत्रात्मादिस्वरूपिणे विराट्प्रजापतेः साक्षाज्जनकाय नमो नमः विश्वतैजसरूपाय प्राज्ञरूपाय ते नमः जाग्रत्स्वप्नस्वरूपाय नमः सुप्त्यात्मने नमः अवस्था साक्षिणे विशुद्धाय तोरीय विशुद्धायातीताये नमः प्रथमाय समस्तस्य जगतः परमात्मने ओङ्कारैकस्वरूपाय शिवाय शिवदप्रभो सर्वविज्ञानसम्पन्न नमो विज्ञानदायिने जगतां योनये तुभ्यं वेधसे नित्य शुद्धाय बुद्धाय मुक्ताय सुखे नमो वाचा मतीताय नमो नमः अप्रमेयाय शांताय स्वयं स्वयंभानाय साक्षिणे नमः पुंसे पुराणाय श्रेयः प्राप्त्येकहेतवे आकाशादिप्रपञ्चाय नमस्तद्रूपशङ्कर मायारूपाय मायाः सत्ताहेतो जनार्दन नमः प्रद्युम्नरूपाय नमः सङ्कर्षणात्मने नमो निरुद्धरूपाय वासुदेवाय ते नमः योगाय योगगम्याय योगानामिष्टसिद्धये नमस्ते मत्स्यरूपाय नमस्ते कूर्मरूपिणे नमस्तुभ्यम्बराहाय नारसिंहाय ते नमः नमो वामनरूपाय नमो रामत्रयात्मने नमः कृष्णाय सर्वज्ञ नमस्ते कल्किरूपिणे कर्मिणां फलरूपाय कर्मरूपाय ते नमः कर्मकर्त्रे नमस्तुभ्यम् नमस्ते कर्मसाक्षिणे नमो विज्ञप्तिरूपाय नमो वेदान्तरूपिणे गुणत्रयात्मने तुभ्यम् नमो निर्गुणरूपिणे अद्भुतायामरेशाय कहेतवे। नमो नक्षत्ररूपाय नमस्ते सोम नमः नम तुभ्यं नमो वज्रधरायते नमस्ते पद्मनाभाय नमस्ते शांगपाणये नमस्तुभ्यं विशालाक्ष नमः श्रीधरनायक नमः संसारतप्तानाम् तापनाशैकहेतवे श्रौतस्मार्तैकनिष्ठानामचिरादेव मुक्तिद अन्येषामपि सर्वेषाम् संसारैक प्रदाव्यय नमोऽसुरभिमर्दाय नमो विद्याधरार्चित क्षीरोदशायिने तुभ्यम् नमो वैकुण्ठवासिने नमो, नमो रागाभिभूतानाम् वैराग्य प्लवदायिने सूतौ वाच इत्थं ब्रह्मर्षिभिः सिद्धैः सनकाद्यैरभिष्टुतः प्रसादमकरोत्तेषाम् श्रीबाराः शरीरभृत् ततः पूर्ववदानीय महीम् साक्षान्महीपतिः विसृज्यरूपम् वाराहम् स्वयम् ब्रह्मा भवद्धरिः सा मही संस्थिता विप्रा जलस्योपरि नौरिव तस्याम् ब्रह्मा महादेवप्रसादादेव सुव्रताः पूर्वसर्गोत्थ विध्वस्तानखिला नमरप्रभुः यथा पूर्वम् द्विजाः स्रष्टुम् मतिम् चक्रे प्रजापतिः इति श्रुत्वा मुनिश्रेष्ठा नैमिषारण्यवासिनः पूजयामासुरत्यर्थम् सूतम् सर्वहितप्रदम् इति श्रीस्कन्दपुराणे श्रीसूतसंहितायाम् शिवमाहात्म्यखण्डे पृथिव्युद्धरणम् नाम नवमोऽध्यायः अथ दशमोऽध्यायः नैमिषीया ऊचुः कथम् ब्रह्मा सृजद्विद्वञ्जगत्सर्वम् चराचरम् सङ्ग्रहेण तदस्माकम् ब्रूहि पुण्यवताम्बरा सूत उवाच सिशिक्षोर्ब्रह्मणस्तस्य ब्राह्मणा वेदवित्तमाः अबुद्धिपूर्वकः सर्गः कल्पादिषु यथा पुरा प्रादुर्भूतोऽम्बिका भर्तुराज्ञयैव तमोमयः तमो मोहो महामोहस्तामिश्रोय्यन्धसङ्गितः अविद्या पञ्चपर्वैषा प्रादुर्भूता महात्मनः पञ्चधावस्थितः सर्गः प्रवृत् तस्तामसो द्विजाः अन्तर्बहिश्च वेदज्ञात् स्वप्रकाशस्तथैव च स्तब्धो निःसञ्ज्ञ एवाय मभवन्मुनिपुङ्गवाः तम् दृष्ट्वा भगवान् ब्रह्मा शिशिक्षुः सर्वमास्तिकाः असाधक इति ज्ञात्वा पुनः सो परमेश्वरः अमन्यन्तास्य वेदज्ञा ब्रह्मणोऽध्यायतः पुनः सर्गो वर्तत दुःखाद्यस्तिर्योतः प्रजापतेः पश्वादिः स तु विज्ञेयस्तिर्यक्श्रोतः समासतः तम् चासाधकमित्येवम् ज्ञात्वा मन्यत्परम् प्रभुः पुनश्चिन्तयतस्तस्य सात्त्विको वर्ततद्विजाः ऊर्ध्वश्रोत इति ख्यातः स्वर्गोऽतीव सुखाबहः देवसर्गैति ख्यातः स तु सत्यपरायणः तमप्यसाधकं मत्वा ब्रह्मा ब्रह्मविदाम्बराः अमन्यन्तपरम् सर्गम् राजसं वैदिकोत्तमाः तस्य चिन्तयतः सृष्टिम् प्रादुरासीच्छिवाज्ञया अर्वाक्ष्रोत इति ख्यातः सर्गो विप्रास्तु मानुषः पुनश्चिन्तयतस्तस्य ब्रह्मणः परमेष्ठिनः महादेवाज्ञया विप्राह सर्गो भवत इति पञ्चविधा सृष्टिः प्रवृत्ता परमेष्ठिनः सर्गस्तु प्रथमो ज्ञेयो महतो ब्रह्मणस्तु सः द्वितीयो वेदविच्छ्रेष्ठास्तन्मात्राणाम् च भौतिकः वैकारिकाख्यो वेदज्ञास्तृतीयः परिकीर्तितः सोऽयमैन्द्रियकः सर्ग इत्येते प्राकृतास्त्रयः चतुर्थो मुख्यसर्गाख्यो मुख्यस्तु स्थावराभिधः तिर्यक् श्रोतस्तु पश्वादिः पञ्चमः परिकीर्तितः षष्ठस्तु देवसर्गाख्यः प्रकीर्तितः अष्टमो मुनिशार्दूला भूतप्रेतादि भूतप्रेतादिसङ्गितः कौमारो नवमः प्रोक्तः प्राकृतो वैकृतश्च सः एषामवान्तरो भेदो मया वक्तुम् न शक्यते अल्पत्वादुपयोगस्य द्विजानाद्य बदाम्यहम् सनकम् च द्विजश्रेष्ठास्तथैव च सनातनम् सनन्दनसमाख्यं च तथैव ब्रह्मवित्तमाः ऋभुं सनत्कुमारं च ससर्जाग्रे प्रजापतिः ब्रह्मणो मानसाः पुत्रा इमे ब्रह्मसमाद्विजाः महावैराग्यसम्पन्ना अभवन् पञ्चसुब्रताः अकर्त्रात्मानुसन्धानाज्जाता एते प्रजापतेः शिवध्यानैकमनसो न चक्रिरे मतिम् सृष्ट्यर्थम् भगवान् ब्रह्मा लोकानामते मुमोह मयया सदस्त दृष्ट्वा पुषोत्तम बुबोधपुत्र ब्र्माणम द्विजाण पिता प्रबोधित्रो विष्णुना विश्वयोनिना महाघोरं तपश्चक्रे ध्यायन् विष्णुम् सनातनम् एवं चिरगते काले न किञ्चित् प्रत्यपद्यत ततः क्रोधो महानस्य ब्रह्मणो जायतास्तिकाः क्रोधेन तस्य नेत्राभ्याम् एतस्मिन् समये तस्य ब्रह्मणः परमेश्वरः अददात् कृपया बुद्धिम् भगवान् करुणानिधिः स पुनर्देवदेवस्य प्रसादादम्बिकापतेः ततापपरमं घोरं तपो विप्राश्चतुर्मुखः सृष्ट्यर्थम् ब्रह्मणस्तस्य भ्रुभ्रोर्घ्राणस्य मध्यतः अविमुक्ताभिराद्देशात् स्वकीयात्तु विशेषतः त्रिमूर्तीनाम् महेशस्य द्विजा असम्भूतो महादेवः सर्वदेव नमस्कृतः अर्धनारीश्वरो भूत्वा प्रादुरासीद् घृणानिधि तमजम् शङ्करम् साक्षात् राशि मुमापतिम् सर्वज्ञम् सर्वकर्तारम् नीललोहितसङ्गीतम् दृष्ट्वा नत्वा महाभक्त्या स्तुत्वा हृष्टः प्रजापतिः उवाच देवदेवेशम् सृजेमा विविधाः भी प्रजाः ब्रह्मणो वचनं देवः श्रुत्वा विश्वजगत्पतिः ससर्ज स्वात्मना तुल्यां शिवो रुद्रान्द्विजोत्तमाः तम् पुनश्चाहदेवेशम् ब्रह्मा विश्वजगत्प्रभुः जन्ममृत्युभयाविष्टाः सृजदेव प्रजा इति एवम् श्रुत्वा महादेवः प्रहस्य करुणानिधिः प्रोवाचाशोभनाः स्रक्ष्ये नाहं ब्रह्मन् प्रजा इमाः अहम् दुःखो दधौ मग्ना उद्धरामि प्रजा इमाः सम्यग् ज्ञानप्रदानेन त्वमेव सृजदुःखाद्याः प्रजाः सर्वाः प्रजापते इत्युक्त्वान्तर्हितः श्रीमान् भगवान् नीललोहितः ततस्तस्य प्रसादेन निवार्यकमलासनः रुद्रानत्यन्तकल्पायून् सृष्टौ प्रवर्तकान् शब्दादीनि च भूतानि पञ्चीकृत्य द्विजोत्तमाः तेभ्यः स्थूलाम्बरम् वायुम् वह्निम् चैव जलम् महीम् पर्वतांश्च समुद्रांश्च वृक्षादीनपि सुब्रताः कलादियुगपर्यन्तान् कालानन्यानपि प्रभुः सृष्ट्वा वेदविदाम् मुख्याः साधकान् प्रभुः मरीचिम् च स्वनेत्राभ्याम् हृदयाद्भृगुमेव च शिरसोऽङ्गिरसं चैव पुलस्त्यं पुलहं व्यानादपानात् क्रतुमीश्वरः दक्षं प्राणात्तथैवात्रिम् श्रोत्राभ्याम् मुनिपुङ्गवाः समानाच्च वसिष्ठाख्यम् सङ्कल्पाद्धर्मसङ्गितम् एवमेता न जः श्रीमान् सृजत् साधकोत्तमान् पुनस्तदाज्ञया विप्रा धर्मः सङ्कल्पसङ्गितः मानवं रूपमापन्नः साधकैस्तु प्रवर्तितः ततश्चतुर्मुखः स्वस्य द्विजाः सृष्ट्वा मूर्तिम् पुनस्त्यक्त्वा शरीरान्तरमाप्तवान् सा तनुर्ब्रह्मणा त्यक्ता रात्रिरूपाभवन् पुनर्ब्रह्माप्तदेहस्य मुखात् सत्त्व विजृम्भितात् सृष्ट्वा सुरानजस्तच्च त्यक्तवान् पुनः तत्पुनर्वेदविश्रेष्ठा अभून्द्रीणाम् दिनं शुभम् पुनश्च सत्त्वसंयुक्तम् शरीरं भगवानजः आस्थाय ब्रह्मविन्मुख्याः पितॄन्सृष्ट्वा विहाय तत् शरीरान्तरमापन्नश्चतुर्वक्त्रः शिवाज्ञया त्यक्ताः मूर्तिर्द्विजाः सा तु सन्ध्यातेनाभवद्विजाः ब्रह्मणो विग्रहादेव रजसा परिवेष्टितात् जग्गिरे मनुजाः सर्वे त्यक्ता तम् तद्विग्रहम् पुनः ज्योत्स्नारूपेण निष्पन्नम् पुनर्देहान्तरम् गतः ब्रह्मा तस्य शरीरात्तु रजसासहिताद्विजाः क्षुत्पिपासाभिभूताश्च राक्षसाः पन्नगास्तथा भूतगन्धर्वरूपाश्च समुत्पन्ना बलान्विताः पुनर्देहान्तरम् गत्वा ततो विश्वजगत्पतिः वयांसि गर्धवान् रासभान् मृगान् सदर्जान्यांश्च विश्वात्मा तथैवोद्गात्रमेव च ऋचं चैव त्रिवृत्सोमं तथा चैव रथन्तरम् अग्निष्टोमादिकम् सर्वम् सहाङ्गेन प्रजापतिः तथैव सर्वनामानि निर्ममे वेदशब्दतः पञ्चीकृतानि भूतानि मुनयः पुरा सर्वेषाम् कारणत्वेन प्रोक्तानि ब्रह्मबादिभिः एवम् विचित्रं जगदन्तरात्मा प्रजापतिः स्वप्नसमं सृष्ट्वा प्रसादतस्तस्य महेश्वरस्य पुनस्तमोरूप